ॐ अथ श्री आञ्जनेय कवचम्। अस्य श्री हनुमत्कवचस्तोत्रमहामन्त्रस्य श्रीरामचन्द्र ऋषिः, गायत्री छन्दः, श्री हनुमान् परमात्मा देवता, मारुतात्मज इति बीजम्, अञ्जनासूनुरिति शक्तिः, श्रीरामदूत इति कीलकम्। मम मनसाभीष्टसिद्ध्यर्थे जपे विनियोगः। श्रीरामचन्द्र उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः, प्रतीच्यां पातु रक्षोघ्नः सौम्यां सागरतारणः। ऊर्ध्वं मे केसरी पातु विष्णुभक्तस्तु मे ह्यधः। लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरम्। सुग्रीवसचिवः पातु मस्तके वायुनन्दनः। फालं पातु महावीरः भ्रुवोर्मध्ये निरन्तरम्। नेत्रे छायापहारी च पातु मां प्लवगेश्वरः। कपोलौ कर्णमूले तु पातु मे रामकिङ्करः। नासायामञ्जनासूनुः पातु वक्त्रं हरीश्वरः। पातु कण्ठं च दैत्यारिस्कन्धौ पातु सुरार्चितः। भुजौ पातु महातेजा करौ तु चरणायुधः। नखान्नखायुधः पातु कुक्षौ पातु कपीश्वरः। वक्षौ मुद्रापहारी च पातु पार्श्वे महाभुजः। सीताशोकप्रहर्ता च स्तनौ पातु निरन्तरम्। लङ्काभयङ्करः पातु पृष्ठदेशे निरन्तरम्। नाभिं श्रीरामचन्द्रो मे कठिं पातु समीरजः। गुह्यं पातु महाप्राज्ञः सखिनी च शिवप्रियः। ऊरू च जानुनी पातु लङ्का प्रासादभञ्जनः। जङ्घे पातु कपिश्रेष्ठः गुल्फं पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। अङ्गान्यमितसत्त्वाढ्यः पातु पादाङ्गुलीः सदा। सर्वाङ्गानि महाशूरः पातु रोमाणि चात्मवान्। हनूमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः। स एव पुरुषश्रेष्ठः भुक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं नरः। सर्वान् रिपून् क्षणाज्जित्वा सपुमान् श्रियमाप्नुयात्। अर्धरात्रौ जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादितापत्रयनिवारणम्। अश्वत्थमूलेऽर्कवारे स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। सर्वरोगाः क्षयं यान्ति सर्वसिद्धिप्रदायकम्। यः करे धारयेन्नित्यं रामरक्षासमन्वितम्। रामरक्षां पठेद्यस्तु हनूमत्कवचं विना। अरण्ये रुदितं तेन स्तोत्रपाठं च निष्फलम्। सर्वदुःखभयं नास्ति सर्वत्र विजयी भवेत्। अहोरात्रं पठेद्यस्तु शुचिः प्रयतमानसः। मुच्यते नात्र सन्देहः कारागृहगतो नरः। पापोपपादकान् मर्त्यः मुच्यते नात्र संशयः। यो वारं निधिमल्पपल्लवमिवोल्लङ्घ्य प्रतापान्वितः। वैदेही घनशोकतापहरणो वैकुण्ठभक्तिप्रियः। अक्षघ्नोज्झितराक्षसेश्वर महादर्पापहारीणः। सोऽयं वानरपुङ्गवोऽवतु सदा त्वस्मान् समीरात्मजः। ॐ ॐ अथ श्री आञ्जनेय कवचम्। अस्य श्री हनुमत्कवचस्तोत्रमहामन्त्रस्य।